මහා මංගල සූත්‍රය ශ්‍රවණය කිරීමෙන් සහ එහි මංගල කරුණු පිළිපැදීමෙන් ඔබේ ජීවිතය යහපත් කර ගැනීමට හැකියාව ලැබේ. ඒ මහානුභාව සම්පන්න අති උතුම් සූත්‍ර දේශනාව අප දැන් ශ්‍රවණය කරමු. නමෝ තස් භගවතු අරහතෝ සම්මා සම්බුද්දස්ස. නමෝ තස් භගවතු අරහතෝ සම්මා සම්බුද්දස්ස. समयं भगवा सावत्र्यं विहरति जेतवने अनाथपिण्डिकस्यारामे अतको अन्यतरा देवता विकंताय रत्या विकंतवन्ना केवलकप्पं जेतवनं गोपादेद्वायेन भगवतेन उपसंकमित्वा भगवन्तं अभिवादित्वा एकमन्तं अट्टासि एकमन्तं पितृगोत्रा देवता भगवन्तं गाताय अज्जपासि बहुदेवा मनुष्या च मङ्गलानि अचिन्तयो सेवनाच बालानं वन्दितानं च सेवना पूजा च पूजनीयानं एतं मङ्गलमुत्तमं पतिरूपदेशवासो च बुद्धे च कथपुण्यतात् सम्मापनिधि च एतं मङ्गलमुत्तमं बहुसज्जं च सिक्वं च विनयो च सुशिक्षितो सुभाषिता च वाचा एतं मङ्गलमुत्तमं मातापितो पट्टानं पुत्रदारस्य सङ्गमो अनाकुला च कम्मन्ता एतं मङ्गलमुत्तमं दानं च धम्मचर्या च ज्ञातकानं च सङ्गमो मङ्गलमुत्तमं आरति विरति पापा मज्जपाना च संयमो अपमादो च धम्मेषु एतं मङ्गलमुत्तमं गारवो च निवातो च सन्तुष्टि च कृतज्ञता बालेन धम्मश्रवणं एतं मङ्गलमुत्तमं कन्ति च सोऽवचस्सता समनानं च दर्शनं बालेन धम्मसागच्छा एतं मङ्गलमुत्तमं तपो च ब्रह्मचर्या च हरियसच्चानदर्शनं निब्बाणसच्चिकिरिया च एतं मङ्गलमुत्तमं बुद्धस्य लोकधम्मे चित्तं यस्नकं गति अशोकं विरजं क्षेमं एतं मङ्गलमुत्तमं एतादृशानि तत्त्वान् सब्बद्धमपराजिता सब्बद्धसुद्धिं गच्छन्ति तं तेषां मङ्गलमुत्तमं एतेन सच्चवज्ये